नमस्काराः सर्वेभ्यः सूरिभ्यः। सिद्धान्तकौमुद्याः भवादिप्रकरण पाठे भवतां समेषां स्वागतम् अस्ति। 87तमः पाठः अद्य वर्तते। विगते पाठे क्षीक्षये इति धातुपर्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे क्षीज अव्यक्ते शब्दे इत्यारभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। क्षीज धातुः वर्तते अव्यक्ते अस्पष्टे शब्दे ध्वनौ अर्थे। लटिति शपि लटि लकारे रूपाणि भवन्ति। क्षीजति क्षीजतः क्षीजन्ति क्षीजसि क्षीजथः क्षीजथा क्षीजामि क्षीजावः क्षीजामः। लिटि धातोर्द्वित्वे क्षीज क्षीज पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे आदिः हल् वर्तते। ककार स्वरः अस्ति ईकारः। ईकार सहितः ककारः शिष्यते, अन्ये हलः लुप्यन्ते। षकारः लुप्यते, जकारः लुप्यते। तर्हि अभ्यासे किं शिष्यते? कि ईकारस्य ह्रस्वः भवति, कि चकारस्य चुत्वं भवति, ची चकारस्य पुनः चर्त्वेन चकार एव भवति। एवं च चिक्षीज सम्मेलने चिक्षीज चिक्षीज चिक्षीजतु चिक्षीजु चिक्षीजिथ चिक्षीजतु चिक्षीज चिक्षीज चिक्षीजिव चिक्षीजिम। लुटि क्षीजिता लिटि क्षीजिष्यति लोटि क्षीजतु लङि अक्षीजत् विधिलिङि क्षीजेत् आशीर्लिङि क्षीज्यात् लुङि अक्षीजीत् दृङि अक्षीजिष्यात्। एवं संक्षेपेण एकैकं रूपम् उक्तम्। अग्रे लज लजि भर्जने धातुः वर्तते। भ्राष्ट्रे चणकाः भर्ज्यन्ते। भर्जनं भ्राष्ट्रे अन्नानां भर्जनं भवति। तस्मिन् अर्थे एतौ धातु वर्तेते। एकः लज धातुः अपरः लजि इति धातुः। प्रथमं लज धातोः रूपाणि वक्तव्यानि। लटि लजति लिटि ललाज लेजतुः लेजुः। हेत्वाभ्यास लोपो भवतः। लुटि लजिता लिटि लजिष्यति लोटि लजतु लङि अलजत् विधिलिङि लजेत् आशीर्लिङि लज्यात् लुङि अलाजित् अलजित्। अतो अलादिर्लघोः इति वृद्धिविकल्पः। लिङि अलजिष्यात्। लजि धातुः इदित् अस्ति। इदित्वात् नुमि नकारस्य अनुस्वारे परसवर्णे लञ्ज इति धातुः भवति। तस्य लटि लञ्जति लिटि ललञ्ज ललञ्जतुः ललञ्जुः लुटि लञ्जिता लिटि लञ्जिष्यति लोटि लञ्जतु लङि अलञ्जत् विधिलिङि लञ्जेत् आशीर्लिङि लञ्ज्यात्। इदित्वात् नकारलोपो न भवति। लुङि अलञ्जित् लिङि अलञ्जिष्यात्। ततोग्रे लाज लाजि भर्त्सने च चात् भर्जने अपि। लाज धातुः लाजि धातुश्च भर्त्सने अर्थे अपि वर्तते भर्जने अर्थे अपि वर्तते। भर्त्सनं निन्दापूर्वकम् उपालम्भः भवति। लाज धातोः रूपाणि लटि लाजति लिटि ललाज ललाजतुः ललाजुः लुटि लाजिता लिटि लाजिष्यति लोटि लाजतु लङि अलाजत् विधिलिङि लाजेत् आशीर्लिङि लाज्यात् लुङि अलाजित् लृङि अलाजिष्यत्।
लाजि धातोः इदित्वात् नुमागमे लाञ्ज इति रूपं भवति। लटि लाञ्जति, लिटि ललाञ्ज, लुटि लाञ्जिता, लृटि लाञ्जिष्यति, लोटि लाञ्जतु, लङि अलाञ्जत्, विधिलिङि लाञ्जेत्, आशीर्लिङि लाञ्ज्यात्, लुङि अलाञ्जित्, लृङि अलाञ्जिष्यात्। जज जजि युद्धे। आंग्ल भाषायां जज शब्दः अस्ति। न्यायालये न्यायालये न्यायाधीशः भवति जजः। सः युद्धं करोति। केन सह युद्धं करोति? जजः। वादी प्रतिवादिनोः मध्ये न्यायः अन्यायः एतयोः मध्ये मानसिकं युद्धं करोति। अस्य पक्षः न्याय्यः अथवा तस्य पक्षः न्याय्यः युद्धेन निर्णयं करोति। अतः जजः अपि संस्कृत शब्द एव। जजति युध्यते। लटि जजति, लिटि जजाज जेजतु जेजुः। एतो अभ्यास लोपो भवतः। लुटि जजिता, लृटि जजिष्यति, लोटि जजतु, लङि अजजत्, विधिलिङि जजेत, आशीर्लिङि जज्यात्, लुङि अजाजीत अजजित, लृङि अजजिष्यात्। जदि अपि वर्तते इदित्वात्ममागमे जंज इति भवति। लटि जंजति, लिटि जजंज जजंजतु जजंजुः, लुटि जंजिता, लृटि जंजिष्यति, लोटि जंजतु, लङि अजंजात, विधिलिङि जंजेत, आशीर्लिङि जंज्यात, लुङि अजंजीत, लृङि अजंजिष्यत्। अग्रे तुज हिंसायाम। हिंसने अर्थे वर्तते तुज धातु लघुपदः। शबादिषु प्रत्ययेषु परतः लघुपद गुणो भवति। उकारस्य ओकारः। लटि तोजति, तोजतः, तोजन्ति। लिटि तुतोज, तुतुजतुः, तुतुजुः। लुटि तोजिता, लृटि तोजिष्यति, लोटि तोजतु, लङि अतोजात्, विधिलिङि तोजेत, आशीर्लिङि तुज्यात्, लुङि अतोजीत, लृङि अतोजिष्यत्। तोजति तुतोजा। तुजी पालने अर्थभेदात् पृथक पाठः कृतः। तुजी धातु इदित वर्तते, पालने अर्थे वर्तते। लटि तुंजति, लिटि तुतुंज, लुटि तुंजिता, लृटि तुंजिष्यति, लोटि तुंजतु, लङि अतुंजत्, विधिलिङि तुंजेत, आशीर्लिङि तुंज्यात्, लुङि अतुंजीत, लृङि अतुंजिष्यात्। गज गजी, गृज गृजी, मुज मुजी शब्दार्थाः। शब्द शब्दनम शब्द क्रियाकरणम एतेषां सर्वेषां धातूनाम् अर्थः अस्ति। गज धातोः रूपाणि लटि गजति, लिटि जगाज जगजतु जगजुः। एतो अभ्यास लोपो न भवतः यतोहि लिन् निमित्तकः आदेशः भवति। लकारस्य कुहोश्चु इति चित्वं जकारः। तस्य जस्त्वेन पुनः जकार एव। लिटि जगाज जगजतु जगजुः। लुटि गजिता, लृटि गजिष्यति, लोटि गजतु, लङि अगजात्, विधिलिङि गजेत, आशीर्लिङि गज्यात्, लुङि अगाजीत अगजीत, लृङि अगजिष्यात्। गजि धातोः इदित्वात् नुमि गंज भवति। लटि गंजति, लिटि जगंज, लुटि गंजिता, लृटि गंजिष्यति, लोटि गंजतु, लङि अगंजत्, विधिलिङि गंजेत, आशीर्लिङि गंज्यात्, लुङि अगंजीत, लृङि अगंजिष्यत्। गृज धातुः वर्तते लघुपदः। उपधागुणे ऋकारस्य रपरपूर्वकम् अर आदेशो भवति। लटि गर्जति, पूर्वं गर्ज धातुः अपि गतः शब्दे अर्थे, तस्यापि गर्जति इति रूपम्। अस्य गृज धातोः अपि गर्जति इति रूपम्। कुत्रचित् रूपभेदोऽपि भवति। कुत्र?
गर्ज धातु अपि गर्जति, गृज धातु अपि गर्जति। एवं लटि इव सर्वेषु लकारेषु रूपाणि समानानि भवन्ति किम्, अथवा कुत्रचित् लकारे रूप भेदोपि भवति, वदन्तु किम् न स्मर्यते। गर्ज धातु लिटि रूपाणि भवन्ति, जगर्ज जगर्जतु जगर्जुः। गृज धातु रूपाणि जगर्ज जगृजतुः जगृजुः। कित्वात् गुणो न भवति, कित्सु प्रत्ययेषु द्विवचने बहुवचने च तत्र रूप भेदः संजातः। एवं आशीर्लिंगी गर्ज धातोः गर्ज्यात्, गृज धातोः गृज्यात्। अस्य गृज धातोः लटि गर्जति, लिटि जगर्ज जगृजतुः जगृजुः। लुटि गर्जिता लिटि गर्जिष्यति, लोटि गर्जतु लङि अगर्जात्, विधिलिंगी गर्जेत, आशीर्लिंगी गृज्यात्, लुङि अगर्जित लिंगी अगर्जिष्यात्। गृजि इदित वर्तते, इदित्वात् नुमि गृञ्ज भवति, लटि गृञ्जति, लिटि जगृञ्ज जगृञ्जतु जगृञ्जुः। लुटि गृञ्जिता लिटि गृञ्जिष्यति, लोटि गृञ्जतु लङि अगृञ्जात्, विधिलिंगी गृञ्जेत, आशीर्लिंगी गृञ्ज्यात्, लुङि अगृञ्जित लिंगी अगृञ्जिष्यात्। मुज धातुः अपि वर्तते, लघुपदः अस्ति, उपधा गुणे लटि मोजति, लिटि मुमोज मुमुजतुः मुमुजुः। लुटि मोजिता लिटि मोजिष्यति, लोटि मोजतु लङि अमोजात्, विधिलिंगी मोजेत, आशीर्लिंगी मुज्यात्, लुङि अमोजित लिंगी अमोजिष्यात्। मुजि धातु इदित अस्ति, नुमागमे मुञ्ज भवति, मुञ्जत्वया यास्यति। नैके नापि समाग गता वसुमती मुञ्ज त्वया यास्यति। स्मर्यते श्लोकः नहीं। मुञ्ज धातोः लटि मुञ्जति, लिटि मुञ्ज, लुटि मुञ्जिता लिटि मुञ्जिष्यति, लोटि मुञ्जतु लङि अमुञ्जात्, विधिलिंगी मुञ्जेत, आशीर्लिंगी मुञ्ज्यात्, लुङि अमुञ्जित लिंगी अमुञ्जिष्यात्। शब्दार्थाः एते गताः। अग्रे गज मदने च, गज धातुः मदने मदावेशे अर्थे अपि वर्तते, अचात् शब्दे अर्थे अपि वर्तते। रूपाणि तु उक्तानि एव, पूर्वमेव आगतः आसीत् धातुः गज गजि। अर्थभेदात् अत्र पुनः पाठः कृतः। वज ब्रज गतौ गत्यर्थकौ एतौ धातु वर्तेते। वज धातोः रूपाणि वजति वजतः वजन्ति, लिटि ववाज ववजतुः ववजु। एत्वाभ्यास लोपौ न भवतः। कुतो न भवतः वदन्तु। लिटि कित्सु एत्वाभ्यास लोपौ किमर्थं न भवतः। अत्र तु लिणनिमित्तादेशादिकं नास्ति, नापि वैरूप्य संपादकं नापि सारूप्य संपादकं। कीदृशम् अपि लिणनिमित्तादेशादिकं न भवति। असंयुक्त हल मध्यस्थः अकारः अपि वर्तते। वकार जकारयोः मध्ये अकारः अस्ति, तर्हि एत्वाभ्यास लोपौ किमर्थं न भवतः। न स्मर्यते सूत्रं, निषेधकं सूत्रं न शस दद वादिगुणानां वादिः वकारादिः वर्तते अयं धातुः। अतः वादित्वात् एत्वाभ्यास लोपौ न भवतः। तत् स्मारितम् अपि ग्रन्थकारेण ववदतुः ववजतुः इति रूपं लिखितम् अस्ति, कोष्ठके अस्ति, कुत्रचित् ग्रन्थे न स्यात्। लिटि ववाज ववजतुः ववजु, ववजित ववजतुः ववज, ववाज ववज ववजिव ववजिमा। लुटि वजिता लिटि वजिष्यति,
लोटी वजतु लंगी अवजत विधिलिंगी वजेत आशीर्लिंगी वज्यात लुंगी अवाजित अवजित लिंगी अवजिष्य व्रज धातु अस्मादेव धातु व्रजः शब्दः अस्ति भागवते गीतम् अस्ति किम् जयति तेऽधिकं जन्मनां व्रजः व्रज व्रज प्रदेश ते जन्मना अधिकं जयति कुतः श्रयत इंदिरा शश्वदत्रहि भवतः जन्मना अत्र इंदिरा लक्ष्मी श्रयते शश्वत् अतः अधिकं जयति ते जन्मना व्रज तस्य मूलम् अयमेव धातु व्रज धातु व्रजन्ति गच्छन्ति जनाः यत्र सः प्रदेशः व्रजः व्रज प्रदेशः व्रज धातोः लटि रूपाणि व्रजति व्रजतः व्रजन्ति लिटि वव्रज वव्रजतु वव्रजुः लुटि व्रजिता लिटि व्रजिष्यति लोटि व्रजतु लंगी अव्रजत विधिलिंगी व्रजेत आशीर्लिंगी व्रज्यात लुंगी एकमेव रूपम् अत्र अतो हलादेर् लघो इति वृद्धि विकल्पो न भवति कुतो न भवति यतो हि अत्र वद व्रज हलन्तस्याचः इति सूत्रेण वद व्रज अनयोः पृथक् ग्रहणात् हलन्तस्याचः इत्येव उक्ते हलन्तो धातुः वर्तते व्रज धातुः तस्य आकारस्य वृद्धिः स्यात् पुनः वद व्रज अनयोः पृथक् ग्रहणं किमर्थं कृतं नेटि इति निषेधबाधनार्थम् अत्र नेटि इति निषेधो न प्रवर्तते पृथक् ग्रहण सामर्थ्यात् नित्यं वृद्धिर्भवति तर्हि एकमेव रूपं भवति अव्राजित वज धातोस्तु रूपद्वयम् अवाजित अवजित तत्र वद व्रज इति सूत्रेण हलन्तलक्षणायाः प्राप्तायाः वृद्धेः नेटि इति सूत्रेण निषेधे कृते अतो हलादिर्लघो इति वृद्धि विकल्पो भवति अत्र तु वद व्रज इति नित्यं वृद्धिः अब्राजित इति एकमेव रूपम् अब्राजित अब्राजिष्टाम् अब्राजिषुः अब्राजीः अब्राजिष्टम् अब्राजिष्ट अब्राजिषम् अब्राजिष्व अब्राजिष्व लिंगी अब्रजिष्यत् एतानि रूपाणि भवन्ति एवं प्रकारेण ये द्वासप्ततिः धातवः उक्ताः व्रज्यन्ताः परस्मैपदिनः ते पूर्णतां गताः अग्रे आत्मनेपदिनः धातवः आयान्ति अथ टवर्गीयान्ताः षाड्यन्ताः अनुदात्तेतः षट्त्रिंशत् संख्यायां षट्त्रिंशत् धातवः अग्रे कथ्यन्ते ते सर्वे टवर्गीयान्ताः सन्ति टकारान्ताः ठकारान्ताः डकारान्ताः डकारान्ताश्च तत्र षट्त्रिंशत् धातुषु अन्तिमः धातुः आयास्यति षाड् धातुः षाड् धातु पर्यन्तं ये धातवः अग्रे कथ्यन्ते ते सर्वे अनुदात्तेतः सन्ति अनुदात्तेत्वात् आत्मनेपदिनो भवन्ति आत्मनेपदिनः धातवः अग्रे कथयिष्यन्ते अद्य पाठविरामः भवतु अत्रैव ओम शांति शांति शांति।